ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಎಲ್ಲರಿಗೂ ಗಣೇಶ ಚತುರ್ಥಿಯ ಶುಭಾಶಯಗಳು. ಈ ಗಣೇಶ ಚತುರ್ಥಿಯ ವಿಶೇಷತೆ ಎಂದರೆ ಇವತ್ತು ಶುಭ ಹಾಗೂ ಶುಕ್ಲ ಯೋಗಗಳಲ್ಲಿ ಗಣೇಶ ಚತುರ್ಥಿ ಬಂದಿದೆ. ಇವತ್ತು ಗಣೇಶ ದೇವರ ಪೂಜೆ ಮಾಡುವ ಸಮಯ ಬೆಳಿಗ್ಗೆ 11:02ರಿಂದ ಮಧ್ಯಾಹ್ನ 1:36ರ ಮಧ್ಯದ ಸಮಯ. ಇವತ್ತು ಬರೀ ಗಣೇಶ ದೇವರ ಪೂಜೆಯನ್ನು ಮಾಡಬೇಡಿ, ಗಣೇಶ ದೇವರ ಜೊತೆ ಗೌರಿ ಮಹಾದೇವ ದೇವರ ಪೂಜೆಯನ್ನು ಕೂಡ ಮಾಡಿ. ಹೀಗೆ ಮಾಡುವುದ್ರಿಂದ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಇಷ್ಟಾರ್ಥಗಳು ನೆರವೇರುತ್ತವೆ. ಇವತ್ತು ನಾವು ಕೇಳುತ್ತಿರುವ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗಣೇಶ ಹೃದಯ ಮಂತ್ರ ಮತ್ತು ಮಹಾಗೌರಿ ಮಂತ್ರ. ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಗಣೇಶ ದೇವರ ತಂದೆಯಾದ ಮಹಾದೇವ ದೇವರು ಅಂದರೆ ಶಿವದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಮತ್ತು ನಂಬಿಕೆಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಸಕಲ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗ್ತದೆ. ಮನೆ ಮನಸ್ಸಿನಲ್ಲಿ ಶಾಂತಿ ಮನೆ ಮಾಡುತ್ತದೆ, ಇಷ್ಟಾರ್ಥಗಳು ನೆರವೇರುತ್ತವೆ, ಮಹಾಸಂಕಷ್ಟಗಳು ಕೂಡ ಪರಿಹಾರವಾಗ್ತವೆ. ತುಂಬಾ ಸಮಯದಿಂದ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ಇದ್ರೆ ಅದು ಕೂಡ ದೂರವಾಗ್ತದೆ. ನಿಮ್ಗೆ ಮನೆಯಲ್ಲಿ ವಿಧಿವತ್ತಾಗಿ ಪೂಜೆ ಮಾಡ್ಲಿಕ್ಕಾಗದಿದ್ರೆ ಗಣೇಶ ದೇವರಿಗೆ 21 ಗರಿಕೆ ಹುಲ್ಲು ಮತ್ತು ಮಲ್ಲಿಗೆ ಹೂವನ್ನು ಇಡಿ. ಅದೇ ರೀತಿ ಗೌರಿ ಮಹಾದೇವ ದೇವರಿಗೂ ಕೂಡ ಮಲ್ಲಿಗೆ ಹೂವನ್ನು ಇಡಿ. ಗಣೇಶ ದೇವರಿಗೆ ಮತ್ತು ಗೌರಿ ಮಹಾದೇವ ದೇವರಿಗೆ ರವೆ ಲಾಡು ಅಥವಾ ಬೂಂದಿ ಲಾಡನ್ನು ಇಟ್ಟು ಅಗರಬತ್ತಿ ಹಚ್ಚಿ ಆರತಿ ಮಾಡಿ ಪೂಜೆ ಮಾಡಿ. ಇವತ್ತು ಇದೊಂದು ತಪ್ಪನ್ನು ತಪ್ಪಿಯೂ ಮಾಡಬೇಡಿ. ಈ ತಪ್ಪು ಮಾಡಿದರೆ ಪೂಜೆ ಮಾಡಿಯೂ ವ್ಯರ್ಥವಾಗಿ ಹೋಗುತ್ತದೆ, ಅಪವಾದ ಬರುತ್ತದೆ ಮತ್ತು ಅಶುಭ ಫಲಗಳು ಕೂಡ ದೊರೆಯಬಹುದು. ಇವತ್ತು ತಪ್ಪಿಯೂ ಆಕಾಶದಲ್ಲಿ ಚಂದ್ರದೇವರನ್ನು ನೋಡಬೇಡಿ, ಏಕೆಂದರೆ ಗಣೇಶ ದೇವರು ಚಂದ್ರದೇವರಿಗೆ ಶಾಪ ಕೊಟ್ಟಿದ್ದಾರೆ. ಯಾರು ಗಣೇಶ ಚತುರ್ಥಿಯ ದಿನ ಚಂದ್ರದರ್ಶನ ಮಾಡುತ್ತಾರೋ ಅವರು ಎಷ್ಟೇ ಒಳ್ಳೆಯವರಾಗಿದ್ದರೂ ಅವರ ಮೇಲೆ ಅಪವಾದ ಬರುತ್ತದೆ ಎಂದು. ಹಾಗಾಗಿ ಇವತ್ತಿನ ದಿನ ತಪ್ಪಿಯೂ ಆಕಾಶದಲ್ಲಿ ಚಂದ್ರದರ್ಶನ ಮಾಡಬೇಡಿ. ಗೌರಿ ಮಹಾದೇವ ಮತ್ತು ಗಣೇಶ ದೇವರು ನಿಜ ಭಕ್ತರಿಗೆ ಶುಭ ಫಲಗಳನ್ನು ಕೊಡ್ಲಿ ಅಂತ ಪ್ರಾರ್ಥಿಸ್ತಾ ನಿನ್ನೆಯ ಪ್ರಶ್ನೆಗೆ ಉತ್ತರವನ್ನು ತಿಳ್ಕೊಳ್ಳುವ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಸ್ವರ್ಣಗೌರಿ ವ್ರತದಲ್ಲಿ ಸ್ವರ್ಣ ಎಂದರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಬಂಗಾರದ ಬಣ್ಣ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಛಾಯಾಮಣಿ ಶಿವಣ್ಣ. ಛಾಯಾಮಣಿ ಶಿವಣ್ಣ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಭಾದ್ರಪದ ಶುಕ್ಲದ ಚೌತಿಯನ್ನು ಏನೆಂದು ಕರೆಯಲಾಗುತ್ತದೆ? A, Sankashtahara Chaturthi, B, Vinayaka Chaturthi, C, Agni Chaturthi, D, Ganesha Chaturthi. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಗಣೇಶ ಹೃದಯ ಮಂತ್ರ ಮತ್ತು ಮಹಾಗೌರಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ, ಓಂ ಶ್ರೀ ಗೌರಿ ಮಹಾದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಗಣೇಶ ಹೃದಯಂ ವಕ್ಷ್ಯೇ ಸರ್ವಸಿದ್ಧಿಪ್ರದಾಯಕಂ ಸಾಧಕಾಯ ಮಹಾಭಾಗಾಃ ಶೀಘ್ರೇಣ ಶಾಂತಿದಂ ಪರಂ. ಓಂ ದೇವಿ ಮಹಾಗೌರ್ಯೈ ನಮಃ. ಗಣೇಶ ಹೃದಯಂ ವಕ್ಷ್ಯೇ ಸರ್ವಸಿದ್ಧಿಪ್ರದಾಯಕಂ ಸಾಧಕಾಯ ಮಹಾಭಾಗಾಃ ಶೀಘ್ರೇಣ ಶಾಂತಿದಂ ಪರಂ. ಓಂ ದೇವಿ ಮಹಾಗೌರ್ಯೈ ನಮಃ. ಗಣೇಶ ಹೃದಯಂ ವಕ್ಷ್ಯೇ ಸರ್ವಸಿದ್ಧಿಪ್ರದಾಯಕಂ ಸಾಧಕಾಯ ಮಹಾಭಾಗಾಃ ಶೀಘ್ರೇಣ ಶಾಂತಿದಂ ಪರಂ. ಓಂ ದೇವಿ ಮಹಾಗೌರ್ಯೈ ನಮಃ. गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम् साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः। गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकम्। साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। ॐ देवी महागौर्यै नमः।